पुरा मया नानाकवीनां विदुषां विषये भाषणानि क्रियन्ते स्म। अद्य तु आदिष्टोऽस्मि मदीयान्येव काव्यानि अधिकृत्य मया भाषणीयम् इति। अयं नूतनो अनुभवः, तथापि प्रयतिष्ये। आदौ मया रचितायाः शारदाम्बास्तुतेः एकं पद्यं श्रावयामि। नानाविद्यासु लब्धुं परिणतिम् अखिलैर्मानवैः पूज्यमानां गद्यैः पद्यैश्च हृद्यैः कविवरनिचयैः सर्वदा स्तूयमानां रागादीन् मुख्यशत्रून् प्रशिशमयिषुभिः योगिभिः सेव्यमानां जह्नोः पुत्रीं जयन्तीं विमलसितरुचा शारदाम्बां नमामः। शारदाम्बायाः स्तुतिः। तत्र ये ये विद्यासु परिणतिं लब्धुमिच्छन्ति ते सर्वे तां पूजयन्ति। गद्यैः पद्यैश्च हृद्यैः कविवरनिचयैः श्रेष्ठानां कवीनां निकरैः समूहैः स्तूयमानां स्तुतिविषयी क्रियमाणां रागादीन् मुख्यशत्रून् शिशमयिषन्ति योगिनः। रागः, द्वेषः, मत्सरः इत्यादयः शत्रवः, अन्तःशत्रवः अस्मासु मध्ये एव वर्तन्ते। तान् ये जिगीषन्ति, जेतुमिच्छन्ति, तादृशैः योगिभिः सर्वदा सेव्यते शारदाम्बा। तादृशीं विमलसितरुचा विमलशुक्लवर्णेन जह्नोः कन्यां जाह्नवीं गङ्गानदीमपि जयन्तीं शारदाम्बां वयं नमामः इति शारदाम्बायाः स्तुतिः इयं तत्र कृता। नागराजकाव्यलहरी इति पुस्तकं तत्र प्रकटितं वर्तते। तादृशनागराजकाव्यलहर्यां प्रथमम् इदं शारदाम्बास्तोत्रं मुद्रितं वर्तते। तत्र एकं पद्यमिदं। तदनन्तरं तत्र ताम् एवं वर्णयामि। वाणीति विश्वजननीति सरस्वतीति वागीश्वरीति विधिवक्त्रविलासिनीति ब्राह्मीति गीरिति सनातनभारतीति हे शारदे कविवराः भवतीं गृह्णन्ति। गृह्णन्ति इत्यस्य स्तुवन्ति इत्यर्थः। भवतीम् एतादृशैः नामभिः कवयः स्तुवन्ति। वाणी इति, विश्वजननी इति, सरस्वती इति, वागीश्वरी इति, विधिवक्त्रविलासिनी। विधेः ब्रह्मणः वक्त्रेषु मुखेषु विलसति इयं। चतुर्मुखमुखाम्भोज वनहंस वधूर्मम इति दण्डी वदति। तादृशस्य ब्रह्मणः मुखे या विलसति सा इति विलासिनी इति। ब्राह्मी इति अमरकोशे ब्राह्मी तु भारती भाषा गीर्वाग्वाणी सरस्वती इति वर्तते। तत् ब्राह्मी इति नाम। गीरिति तत्रैव गीः इति शब्दः रेफान्तः शब्दः। सनातनभारती वेदभारती शाश्वती भारती इत्यर्थः। इति हे शारदे त्वां भवतीं कविवराः गृह्णन्ति स्तुवन्ति इति। अत्र वेदान्तदेशिकानां
लक्ष्मीस्तुतौ एवं वर्तते। अस्येषाना भवति जगतः संश्रयन्ती मुकुन्दं लक्ष्मी पद्मा कमलनयना विष्णुपत्नीन्दिरेति इति तानि नामानि तत्र एवं एतादृशैः नामभिः जनाः लक्ष्मीं स्तुवन्ति इति तत्र वर्तते। तत्स्फूर्त्या अत्र शारदायाः विषये एतैः नामभिः भवती स्तूयते कविभिः इति वर्णना कृता। तदनन्तरं तत्र भारतीतीर्थस्तुतिः इति एकः भागः वर्तते। जगद्गुरूणां भारतीतीर्थसंयमिनां नाम को वा न जानाति प्रपञ्चे। अद्य यदि यः कश्चित् संस्कृतज्ञः इति आत्मानं भावयितुम् इच्छति चेत् श्रीचरणानां पुरस्तादुपविश्य एकं वाक्यं वक्तव्यम्। अयं विद्वान् अयम् अविद्वान् इति कथं निश्चिनुमः इति चेत् यदि भारतीतीर्थाः तस्य वाचं श्रुत्वा एकदा शिरः आन्दोलयन्ति तर्हि सः विद्वान्, तत्र संशयः एव नास्ति। तेषां विषये कानिचित् पद्यानि रचितानि, तत्र पद्यद्वयं श्रावयामि। पिनष्टियः पापचयं तपोभिः वेदोक्तमार्गं विशिनष्टिवाग्भिः न द्वेष्टि कञ्चित् न च वष्टि किञ्चित् तं भारतीतीर्थगुरुं नमामि। यः गुरुः पापचयं तपोभिः पिनष्टि पूर्णतया नाशयति चूर्णयति इति पिनष्टि इति। पिनष्टियः पापचयं तपोभिर् वेदोक्तमार्गं विशिनष्टि वाग्भिः। यदा वाचः जगद्गुरूणां मुखात् निर्गच्छन्ति तदा तत्र वेदोक्तमार्गमेव सर्वदा ते प्रतिपादयन्ति। एतादृशस्य वेदोक्तस्य सनातनधर्मस्य रक्षणाय जगद्गुरूणाम् अत्र आविर्भावः। न द्वेष्टि कञ्चित्, कञ्चिदपि न द्वेष्टि, द्वेषविषयी करोति। द्विष अप्रीतौ इति धातुः। न च वष्टि किञ्चित्, किञ्चिदपि न वष्टि, नेच्छति इत्यर्थः। इच्छा तेषां कस्मिन्नपि लौकिके वस्तुनि नास्ति। वशकान्तौ इति धातुः। कान्तिरिच्छा इति भट्टोजीदीक्षिताः तत्र कथयन्ति। कान्तिशब्दस्य इच्छा इत्यर्थः। कमुधातोः उत्पन्नः कामः इति वर्तते खलु, तथा कान्तिः इति। न शोभा अपि तु इच्छा इति। न च वष्टि किञ्चित्, न किमपि ते इच्छन्ति इति। न च वष्टि किञ्चित् तं भारतीतीर्थगुरुं नमामि। अन्यत् पद्यं श्रीभारतीतीर्थपदाब्जयुग्ममद्राक्ष्म तद्वाक्यसुधाम् अपाम अधाम धामाधिकमद्यधन्याः इति ब्रुवाणाः विलसन्ति भक्ताः। भक्ताः शृङ्गगिरिं गत्वा तत्र जगद्गुरूणां सन्निधाने तेषां वाक्यानि शृण्वन्ति। अहो अद्य वयम् अश्रौष्म भारतीतीर्थगुरोः पादपद्मं वयम् अद्राक्ष्म अपश्याम इत्यर्थः। लुङि प्रयोगः तत्र दृश्यधातोः लुङि अद्राक्षीत् अद्राष्टाम् अद्राक्षुः अद्राक्षी अद्राष्टम् अद्राष्ट अद्राक्षम् अद्राक्ष्व अद्राक्ष्मा इति। श्रीभारतीतीर्थपदाब्जयुग्मम् अद्राक्ष्मा तद्वाक्यसुधाम् अपामा अपिबामा इत्यर्थः। लुङि पाधातोः
अपाम इति रूपं भवति। सार्वधातुकेषु लकारेषु पिबादेशः भवति, किन्तु लुङ् आर्धधातुकः, तस्मात् तत्र पा इति रूपमेव तत्र अवशिष्यते। अपाम अपिबाम पीतवन्तः इत्यर्थः। अधाम धामाधिकम् अद्य अद्य अधिकं धाम अधिकां शोभाम् अधाम वयं प्राप्तवन्तः। दुधाय् धारणपोषणयोः इत्यस्य लुङि रूपम् अधात् अधाताम् अधुः अधाः अधातम् अधात अधाम् अधाव अधाम इति अधाम इति अत्र प्रयोगः कृतः। अधाम धामाधिकमद्यधन्याः इति ब्रुवाणाः एवं कथयन्तः भक्ताः विलसन्ति इति जगद्गुरूणां स्तुतिः। एतदनन्तरं सूक्तिद्विशति इति मया रचितः ग्रन्थः। तत्र पद्यानां 102 वर्तते, सूक्तिद्विशति। तस्मिन् ग्रन्थे अयं विशेषः, यदा अहम् अमेरिकादेशं गतः, मम जामाता च सुता च तत्र आस्ताम्। मम सुतायाः तदानीं प्रसवः सन्निहितः आसीत्, तस्मात् अहञ्च मम भार्या च तत्र अगच्छाव। तत्र गत्वा तदानीं मम भार्यायास्तु सततं तत्र कार्यं वर्तते, गर्भिण्याः अवलोकनादिकं। मम किं कार्यं वर्तते? अहं तु सर्वदा अलसः। अतः तदानीं सूक्तिद्विशति तत्र विरचिता। अयं ग्रन्थः तत्र व्यरचि मया। तस्मिन् ग्रन्थे पद्यद्वयम् उदाहरामि। प्रथमं पद्यं विनायक वर्णनरूपं, विघ्नेश्वरस्य वर्णनरूपं। ग्रन्थस्य निर्विघ्ना परिसमाप्तिः भूयात् इत्युद्देशेन रचितं पद्यं। विशेषं पश्यन्तु भवन्तः। करोतु नः शुभं सदा विनायको भवात्मजो, य आखुवाहनोऽपि सन् विनायकं जवे जयेत्। यदङ्घ्रिसेवया क्षणे भवेद्बुधो विनायको, विनायकं सतां भवेत् न कार्यसिद्धिरञ्जसा। मुदाकरात्तमोदकं सदा विमुक्तिसाधकम् इति पञ्चचामरवृत्तं। लघुर्गुरुर्निरन्तरं भवेद्धि पञ्चचामरम् इति। तस्मिन् छन्दसि इदं पद्यं रचितम्। अत्र पुनः श्रावयामि। तत्र विनायकशब्दः चतुर्षु पादेषु चतुर्षु अर्थेषु प्रयुक्तः। अतः शृण्वन्तु। करोतु नः शुभं सदा विनायको भवात्मजो। भवात्मजः, भवः इति ईश्वरस्य नाम, शिवस्य नाम। शिवात्मजः विनायकः, विघ्नराजः। विनायको विघ्नराजो द्वैमातुरगजाननः इति अमरकोशः। विनायकः नः अस्माकं सदा शुभं करोतु इति प्रथमपादे विनायकशब्दस्य विघ्नेश्वरः इत्यर्थः। द्वितीयपादे य आखुवाहनोऽपि सन् विनायकं जवे जयेत्। यः विघ्नेश्वरः आखुवाहनः, आखुशब्दस्य मूषिकः इत्यर्थः। आखुवाहनः सन्नपि केवलं सः आखोः उपरि उपविष्टः, तथापि विनायकं जवे जयेत्। जवे वेगे विनायकं विशब्दस्य पक्षी इत्यर्थः। विः पक्षी परमात्मनोः इत्यमरः। विहि पक्षी। वीणां नायकः विनायकः,
गरुडः इत्यर्थः। गरुडमपि अयं जवे जयेत्, वेगे जेष्यति तादृशः। यद्यपि सः आखौ उपविष्टः तथापि तं गरुडमपि वेगे जयति इत्यर्थः। तृतीयपादे यदङ्घ्रिसेवया क्षणे भवेद्बुधो विनायको। यदङ्घ्रिसेवया, यत् पादसेवाकरणेन अविनायकः इति तत्र पदच्छेदः। भवेद्बुधो विनायको, पूर्वरूपसन्धि। अविनायकः, अविशब्दस्य मेषः इत्यर्थः। कन्नडभाषायां कुरि इति कथ्यते, तस्य अविः इति संस्कृतभाषायां नाम। अवीनां नायकः यः मेषान् पालयति तादृशः अविनायकः। अविनायकः अपि यस्य अङ्घ्रिसेवया, यत् पादशुश्रूषया पंडितः भवेत्, क्षणे भवेत् बुधः, तादृशः विघ्नेश्वरः। चतुर्थपादे विनायकं सतां भवेन्न कार्यसिद्धिरञ्जसा। तत्र पद्यद्वयं, पदद्वयं। विना इति अन्यत् पदं, यकम् इति अन्यत् पदं। विनायकं सतां भवेत् न कार्यसिद्धिरञ्जसा। सतां सत्पुरुषाणां कार्यसिद्धिः अंजसा, शीघ्रम् इत्यर्थः। अंजसा इति अव्ययस्य शीघ्रम् इत्यर्थः। शीघ्रं कार्यसिद्धिः न भवेत्। विना यकं, यकम् इत्यस्य यम् इत्यर्थः। यं विना इत्यर्थः। अव्यय सर्वनाम्नाम् अकच् प्राक्तेः इति सूत्रं वर्तते। अव्यय सर्वनाम्नाम् अकच् प्राक्तेः, अकच् इति प्रत्ययः मध्ये भवति। तेन इदानीं शनैः, शनकैः, उच्चैः, उच्चकैः इत्यादि रूपाणि भवन्ति। अकच् प्रत्ययः मध्ये भवति चेत् तेः प्राक् इति वदति। तेः प्राक् अकच् प्रत्ययः अक इति भवति। एवम् अव्यय सर्वनाम्नाम् इत्युक्तत्वात् यत् इति सर्वनाम्नः अकच् प्रत्यये कृते यकः, यकौ, यके इति रूपं भवति। यः, यौ, ये इत्यस्य यकः, यकौ, ये, यके इति रूपं भवति। तत्र यकं, यं विना, यं विघ्नेश्वरं विना सतां कार्यसिद्धिः अंजसा न भवति। तादृशं सादृशः विघ्नेश्वरः नः शुभं करोतु इत्यर्थः। विनायकशब्दस्य चतुः प्रयोगः अन्येषु अन्येषु अर्थेषु। तस्मिन्नेव ग्रन्थे सूक्तिद्विशत्याम् अन्यत् पद्यं किमिहमखिशवृन्दे साध्यते नृत्यगीतैः किमिह वचनपाठैः सन्निधौ मर्कटानां निगमनिपुणघोषैः किं फलं हूणवीथ्याम् अरसिकजनगोष्ठ्यां किं कवेर्वाग्विलासैः। यत्र रसिकाः न सन्ति, अरसिकाः, तेषां गोष्ठी, तत्र कवेः वाग्विलासैः किं प्रयोजनं। तत्र पूर्वैः कविभिः उक्तम् इतरपापफलानि यदृच्छया विलिखितानि सहे चतुरानन अरसिकेषु कवित्वनिवेदनं शिरसि मालिक मालिक मालिका। अन्यानि पापफलानि कामं लिख, अहं सर्वं सहिष्ये, तत्र चिन्ता नास्ति। किन्तु मां कविं कृत्वा ये रसं न जानन्ति, अनुभवितुं न जानन्ति, तादृशानां गोष्ठ्यां काव्यश्रावणं मम शिरसि मालिक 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 इति त्रिः वदति। तथा अत्र तस्य
दृष्टान्ताः कथिताः किमिह महिषवृन्दे साध्यते नृत्यगीतैः इति। महिषाः तत्र वर्तन्ते, महिषाणां वृन्दं, तत्र गत्वा यदि काचित् नृत्यं करोति अथवा गायति किं प्रयोजनं, ते कथं जानन्ति। किमिह वचनपाठैः सन्निधौ मर्कटानां कपीनां वृन्दे तेषां समीपे यदि वचनपाठः क्रियते तदानीं किं प्रयोजनं। निगमनिपुणघोषैः किं फलं हूणमित्या। हूणाः करुणाहीनाः ब्राह्मणगणं तृणवन् न गणयन्ति इति वेङ्कटाध्वरी वदति, विश्वगुणादर्शचम्प्वां वदति। तथा तादृशहूणवीथ्यां गत्वा निगमनिपुणाः घोषं कुर्वन्ति चेत्, वेदघोषं कुर्वन्ति चेत् किं वा प्रयोजनं, सर्वथा प्रयोजनं नास्ति। तथैव अरसिकजनगोष्ठ्यां किं कवेर् वाग्विलासैः। मम संस्कृतभाषायाम् एतादृशं पाण्डित्यं वर्तते, एतादृशीः रचनाः अहं कर्तुं समर्थः इति विद्वान् तत्र भाषते चेत् तस्य केवलं कण्ठशोषणम्, अन्यत् किमपि प्रयोजनं नास्ति इति अभिप्रायः। तदनन्तरं नागराजशतकं। नागराजशतके द्वित्राणि पद्यानि श्रावयामि। तत्र प्राचीनैः उक्तं छन्दः न उपयुक्तम्, अपि तु कन्नडभाषायां भावगीते इति कथ्यते खलु, तत्र यादृशं छन्दः उपयुज्यते तादृशम् उपयुज्य तत्र पद्यानि रचितानि। योद्यशेते सुखं मृदुकुसुममञ्चके भुङ्क्ते च दुग्धौदनं हेमपात्रे भूमिशय्यः पुनर्भोक्ष्यते भिक्षुवत् सक्तून् परेद्युस्स नागराजा। तत्र सर्वेषां पद्यानाम् अन्ते नागराजशब्दः वर्तते। नागराज इति आत्मानं सम्बोध्य कविः अत्र कथितवान्। यः अद्य मृदुकुसुममञ्चके पुष्पशयने हंसतूलिकातल्पे यः अद्य शेते शयित्वा सुखम् अनुभवति, दुग्धौदनं हेमपात्रे भुङ्क्ते, क्षीरान्नं सुवर्णपात्रे सुवर्णभाजने भुङ्क्ते, तादृशः श्रीमान् अद्य सः परेद्युः परस्मिन् दिने यदि दैवं विमुखं भवति तदानीं भूमिशय्यः भूमावेव शेते। पूर्वस्मिन् दिने तादृशे मृदुनि शयने सः शेते स्म, किन्तु अद्य भूमावेव सः शेते। भिक्षुवत् सक्तून् भुङ्क्ते। उदारैः कैश्चित् कयाचित् गृहिण्या यत् क्षिप्तं सक्तुरूपं। सक्तुशब्दस्य अर्थः ज्ञातो वा? हिट्टु इति कथ्यते कन्नडभाषायां, पिष्टं, तस्य सक्तुः इति। वेदेषु अयं शब्दः प्रयुक्तः। सक्तुमिव तितौना पुनन्तो यत्र धीराः मनसा वाचमक्रता इति। तद् अत एव अस्माकं ग्रामे उपाकर्म अनन्तरं तत्र सत् हिट् कोड्तारे इति। सत्तु इति कन्नडभाषायां यत् कथ्यते तत् सक्तु शब्दात् उत्पन्नं। सक्तु इति वक्तुम् अशक्ताः। सत्तु इत्यस्य हिट्टु इत्यस्य एक एव अर्थः, तथापि सत् हिट् कोड्तारे इति रूढिः वर्तते। तत्र तादृशान् सक्तून् भुङ्क्ते, अन्यत् किमपि तस्य भोजनाय नास्ति। एवं दैवपरिवर्तनेन
मनुष्यस्य जीवने कथं परिवर्तनं भवति इति अत्र कविः वदति। धीरोऽपि वीरः सुरसुन्दरोऽपि प्रियो न कस्यापि धनेन हीनः क्रूरोऽपि चोरोऽपि गुणेष्वसारो धनैः प्रियः स्यात् ननु नागराजा। लोके धनस्य महिमा। यदि कश्चित् दरिद्रः निर्धनः तर्हि तस्य गुणाः शतशः सन्तु न कोऽपि गणयति। धीरोऽपि धीमान् सूरिः कृतिकृष्टिः लब्धवर्णो विचक्षणः। धीरो मनीषी ज्ञः प्राज्ञः संख्यावान् पंडितः कविः इत्यमरः। तादृशधीरोऽपि वीरः सन् युद्धे वीरः वर्तते। वीरशब्दादेव आङ्ग्लभाषायां हीरो इति शब्दः उत्पन्नः। वीरः सुरसुन्दरोऽपि शरीरेपि तस्य सौन्दर्यं वर्तते, सौष्ठवं वर्तते। एवं सर्वे गुणाः सन्ति, किन्तु धनेन हीनः कस्यापि न प्रियः। यस्य तु धनम् अस्ति तादृशः क्रूरोऽपि क्रौर्यं तस्मिन् वर्तते। चोरोऽपि नानाविधं चौर्यं तेन कृतं। भूमिचौर्यं, सर्वकारद्रव्यचौर्यं सर्वमपि कृतवान्। तथापि गुणेषु असारोऽपि सारहीनोऽपि धनैः प्रियः स्यान्ननु सर्वेषाम् इष्टः खलु। यस्यास्ति वित्तं स नरः कुलीनः, स पण्डितः, स श्रुतवान्, गुणज्ञः। सर्वे गुणाः काञ्चनम् आश्रयन्ति इति प्राचीनैः कथितं। स एव अभिप्रायः अस्मिन् श्लोके मया कथितः। अन्यदेकं पद्यं तत्र, इदं तु छन्दोनुगुणतया रचितं। केचित् कार्यात् समधिकफलं प्राप्नुवन्ति प्रवीणाः केचित् कार्ये सममिह फलं योग्यकाले लभन्ते। कार्यं कृत्वा कतिचन फलं शून्यमश्नन्ति लोके किं वा ब्रूमो विधिरिह बली निर्णये नागराजा। लोके त्रिधा जनाः वर्तन्ते, त्रिप्रकाराः जनाः। केचन अतीव अदृष्टशालिनः, सुदैवशालिनः। अतः ते किं कुर्वन्ति इति चेत् किञ्चित् कार्यं कृत्वा, अल्पमेव कार्यं कृत्वा समधिकफलं प्राप्नुवन्ति। तस्य कार्यस्य यावत् फलं ततोपि अधिकं प्राप्नुवन्ति। तादृशाः वर्तन्ते। तैः विद्वत्त्वं न प्राप्तं, कवित्वं तेषां जन्मन्यपि एक अनुष्टुप् श्लोकः अपि न रचितः। तादृशाः अत्युन्नते पदे विश्वविद्यालयस्य कुलपतेः पदे स्थाप्यन्ते। पश्यामः, सर्वाः प्रशस्तयः याः वर्तन्ते लोके ताः सर्वाः तैः लभ्यन्ते। किं कुर्मः? सुदैवं तेषां। केचित् कार्यात् समधिकफलं प्राप्नुवन्ति प्रवीणाः, केचित् कार्ये सममिह फलं योग्यकाले लभन्ते। केषाञ्चन तेषां यावती योग्यता, यावत् कर्म, तदनुगुणं तावदेव फलं, न अधिकं न अल्पं, तावत् लभन्ते। केचित् कृत्वा कार्यं कृत्वा कतिचन फलं शून्यमश्नन्ति लोके। दुर्दैवाः अपि लोके वर्तन्ते।
तेषां पाण्डित्यं तेषां कविताशक्तिः सर्वमपि वर्तते, किन्तु अध्ययनं कृत्वा मध्याह्ने उपवासः इति नीतिमनुसृत्य तेषां भोक्तुम् अन्नमपि नास्ति। तादृशानपि पश्यामः। किं कुर्मः? किं वा ब्रूमो विधिरः बली निर्णये नागराजा। विधिरेव निर्णये बली बलवान्, अस्माभिः किमपि तत्र कर्तुं न शक्यते इति। इदं नागराजशतकात् आकलितं। तदनन्तरं अस्मिन्नेव वर्षस्य आरम्भे शार्दूलविक्रीडितशतकं मया रचितं। तत्र सर्वाणि पद्यानि शार्दूलविक्रीडितछन्दसि मया निर्मितानि। तत्र पद्यद्वयं श्रावयामि। कवित्वस्य शक्तिः कथम् उत्पद्यते? एकस्मिन् उत्पद्यते, अन्यस्मिन् नास्ति। कथम् उत्पद्यते? तत्र पूर्वं तपः कर्तव्यं। तपसा विना कवित्वं न लभ्यते। तपः इति अरण्ये गत्वा कस्यचन वृक्षस्य अधस्तात् दीर्घाणि श्मश्रूणि तत्र रोहयित्वा स्थातव्यम् इति नास्ति। तपः अन्यादृशं। कथं तत् इति चेत् वेदे व्याकरणे पुराणनिकरे रामायणे भारते सम्यक् ज्ञानम् एतदपेक्षितम्। अहमपि कविः भवामि इति चेत् प्रथमं श्रमः कर्तव्यः। ओलिम्पिक्स् स्पर्धासु धावने प्रथमं स्थानम् अहं लप्स्ये इति सर्वेषाम् आशा वर्तते, किन्तु तदर्थम् आशैशवात् आबाल्यात् तथा धावित्वा शरीरे शक्तिः सम्पादनीया। तादृशं तपो विना न लभ्यते तत्र प्रशस्तिः। तथैव कवित्वेपि प्रथमं भवद्भिः श्रमः कर्तव्यः। वेदे व्याकरणे पुराणनिकरे रामायणे भारते सम्यक् ज्ञानम्। अपूर्ववस्तुरचना शक्तिश्च सम्पादनीया। पूर्वैः कविभिः यदुक्तं ततः किञ्चिदधिकम् अहं वक्तुं समर्थः। कति कवयः कति कृतयः कति गुप्ताः कति सुप्ताः कति लसन्ति तावन्ति काव्यानि वर्तन्ते, किन्तु पूर्वैः अनुक्तं यत्किञ्चित् सरस्वती मम मनसि स्फोरयति चेत् सा वक्तव्या, तदानीमेव कवित्वं। तस्मात् अपूर्ववस्तुरचना शक्तिश्च नित्योद्यमः। प्रतिदिनमपि तत्र उद्यमः कर्तव्यः। नैरन्तर्यम् अपेक्षितं। तादृश निरन्तरः प्रयत्नः अपेक्षितः। अतः नित्योद्यमः। देवाराधनतत्परत्वम् अपेक्षितम्। अतुला श्रद्धा। श्रद्धया विना लोके किमपि न सिद्ध्यति। श्रद्धामयोऽयं पुरुषः इति भगवान् गीतासु वदति। तस्मात् श्रद्धा अपेक्षिता। गुरूणां कृपा। गुरुकृपां विना अस्मिन् लोके न कोऽपि किमपि साधितवान्। गुरूणां कृपा। एतत् सर्वमपि सत्काव्यस्य जनेर्निदानं। जनिः जन्म इत्यर्थः। जनिरुत्पत्तिरुद्भवः इत्यमरः। उत्पत्तिः। सत्काव्यस्य जनेः सत्काव्यस्य उत्पत्तेः कारणं भवति।
सत्काव्यस्य जनेर्निदानं कर्णाटकभाषायां निदानम् इति मन्दता इत्यर्थे उपयुज्यते अपि तु अस्य शब्दस्य मूलार्थः निदानम् इति आदिकारणं निदानन्त्वादिकारणम् इति अमरः अतः सत्काव्यस्य इदं निदानं भवति सत्काव्यस्य जनेः निदानं पुनः काव्यरचनावेलायाम् अमला बुद्धिः मालिन्यरहिता शुद्धा बुद्धिः तत्र मम भार्या तण्डुलान् आनेतुम् आदिष्टवती मया तस्मै एतावद् ऋणं दातव्यं धनं कथं सम्पादयामि इत्यादयः आलोचनाः दूरीकरणीयाः यदि अहं कवित्वं रचयितुं प्रारभे तदानीम् एतादृश्याः आलोचनाः चिन्तनाः मा भूवन् तस्मात् विमला बुद्धिः प्रसन्नं मनः मनः प्रसन्नं यदि भवति तदानीमेव कवितां रचयितुं शक्यं मनसः प्रसादः अपेक्षितः एतत् सर्वमपि श्रेष्ठस्य काव्यस्य रचनायां कारणं भवति इति शार्दूलविक्रीडितशतके मया तत्र प्रतिपादितम् अन्यत् पद्यं तत्र विद्याः सन्ति सहस्रशो भुवि नरैर्ज्ञेयाः न कोऽपि क्षमस्ताः प्राप्तुं स्वयमेव तद्गुरुजनः सर्वैरुपास्यो गुणी श्रद्धालुर् गुरुभक्तिमान् विविदिशुर्दर्भग्रबुद्धिस्तथा शिष्यः स्यात् विनयी विचारणपरो ज्ञानार्जनैकव्रतः विद्याः लोके बह्व्यः सन्ति यदि अस्मभ्यं 102 वर्षाणाम् आयुः दीयते तदानीमपि सर्वाः विद्याः आर्जयितुं न शक्नुमः वर्षाणां 103 वा वर्षाणां 104 वा दीयतां तदापि न पूर्यते लोके विद्यानाम् असीमत्वम् एकस्यां विद्यायां प्रावीण्यं प्राप्तुमपि महान् श्रमः अपेक्षितः का कथा सर्वासां विद्यानां जनाः सर्वम् इच्छन्ति मया तदपि ज्ञेयम् एतदपि ज्ञेयम् एतदपि ज्ञेयम् इति एवं विद्याः बह्व्यः सन्ति विद्याः सन्ति सहस्रशो भुवि नरैः ज्ञेयाः एताः न कोऽपि क्षमः ताः प्राप्तुं स्वयमेव अहमेव अतीव बुद्धिमान् मम कुशाग्रधीः अस्ति अतः सर्वं स्वयम् अहम् अभ्यस्यामि स्वयं ज्ञास्यामि इति न चिन्तनीयम् एकैकस्यामपि विद्यायां रहस्यं वर्तते गुरोः मुखात् तत् न ज्ञायते चेत् अहं विद्यावान् इति वक्तुं न शक्नोमि अहम् अतीव बुद्धिमान् अहं स्वयं सङ्गीतं ज्ञास्यामि इति न गुरोः पुरस्तात् उपविश्य सा रे गा मा इति तत्र प्रतिदिनं कथनीयं तत्र कस्मिन् स्वरे किं रहस्यं वर्तते इति गुरुः निवेदयति गुरुकृपां विना न सिद्ध्यति अतः न कोऽपि क्षमस्ताः प्राप्तुं स्वयमेव तत् गुरुजनः सर्वैरुपास्यो भुवि इति अयं नियमः तत्र शिष्यः कीदृशः भवेत् श्रद्धालुः का नाम श्रद्धा शास्त्रस्य गुरुवाक्यस्य सत्यबुद्ध्यावधारणा सा श्रद्धा कथिता सद्भिः
यया वस्तूपलभ्यते। मम गुरोः किं जानाति, तस्य वस्त्रमेतादृशं वर्तते, तस्य अलङ्कारः एव नास्ति इति गुरावेव श्रद्धा न वर्तते चेत् जन्मनि कदापि विद्या न लभ्यते। श्रद्धा अपेक्षिता। इदं शास्त्रं मया अभ्यस्यते, इदं निरर्थकं शास्त्रम् अर्थहीनम् इति बुद्धिः वर्तते चेत् शास्त्रस्य हृदयं कथं जानीमः। अतः शास्त्रस्य गुरुवाक्यस्य सत्यबुद्ध्या अवधारणा, सा श्रद्धा कथिता सत्य। तयैव श्रद्धया विद्या लभ्यते। तस्मात् शिष्यः श्रद्धालुः भवेत्। यदि भवतः श्रद्धा नास्ति अत्र प्रवेशः न कर्तव्यः। मम संस्कृतभाषायां श्रद्धा नास्ति इति चेत् किमर्थम् आगच्छसि? तवापि कालस्य अपव्ययः, गुरोरपि कालस्य नाशः। तस्मात् यत्र श्रद्धा वर्तते तत्रैव प्रवेशः कर्तव्यः, अन्यथा दूरे तिष्ठ। श्रद्धालुः गुरुभक्तिमान् गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं ततः किं ततः किं ततः किं ततः किं। स्वदेशेषु धन्यः विदेशेषु मान्यः गद्यञ्च पद्यञ्च सर्वं करोति गुरोरङ्घ्रिपद्मे मनश्चेन्न लग्नं ततः किं ततः किं ततः किं ततः किम्। अतः गुरुभक्तिमान् विविदिषुः, वेदितुम् इच्छुः विविदिषुः। एतदहं जिज्ञासे, अहं ज्ञातुमिच्छामि इति विविदिषा भवेत्। विवेकानन्दस्वामिनां प्रथमं विविदिशानन्दः इति नामकृतं, तदनन्तरं विवेकानन्दः इति नामकृतं। विविदिशा इति अतीव अपेक्षिता। विविदिषुः दर्भग्रबुद्धिस्तथा। शास्त्रं कष्टं, सुलभमिति न चिन्तनीयं। व्याकरणं वा न्यायशास्त्रं वा वेदान्तशास्त्रं वा यस्य अन्यत् किमपि कर्म नास्ति सः इदं शास्त्रम् अभ्यस्यतु इति बुद्धिः मा भूत्। तत्र कुशाग्रधिषणैः एतत् ज्ञातव्यम्। अतः तादृशी बुद्धिः। तथा शिष्यः स्यात् विनयी, विनयवान्। वेदान्तदेशिकाः कथयन्ति शिष्यस्य लक्षणे प्रश्नकालप्रतीक्षा इति। गुरुः वर्तते, यदा कदापि प्रश्नं पृच्छामि यथेच्छमिति न, प्रतीक्ष्य गुरूणां यदा तत्र अवकाशः वर्तते तदानीं प्रश्नः कर्तव्यः। तादृशः विनयी विचारणपरः ज्ञानार्जनैकव्रतः शिष्यः। तादृशः शिष्यः विद्याम् अभ्यस्येत्, तेनैव विद्या लभ्यते, अन्यथा। ततः शतवृत्तशतकम् इति मया रचितं वर्तते। छन्दशास्त्रस्य ज्ञानं शिष्येषु उत्पद्यताम्। मया वृत्तरत्नाकरः पाठ्यते स्म विदेशविद्यार्थिभ्यः। तदा किञ्चित् छन्दः तत्र भवति, मालिनीछन्दः भवति, शार्दूलपीडितं भवति। अस्मिन् छन्दसि भवता रचयितुं शक्यं वा इति ते पृच्छन्ति स्म। एतानि छन्दांसि प्राचीनैः कविभिः तत्र प्रयुक्तानि, भवता कर्तुं शक्यते वा इति। तदानीम् एकैकं पद्यं मया रच्यते स्म। तादृशानि पद्यानि अत्र नियोज्य ततश्च अन्येषां छन्दसां कानिचित् पद्यानि नूतनतया रचयित्वा शतवृत्तशतकम् इति। 100 पद्यानि वर्तन्ते, वृत्तानां शते भिन्नेषु भिन्नेषु वृत्तेषु तत्र पद्यानि रचितानि।
तत्र एकं पद्यं मत्तेभविक्रीडितम् इति एकं छन्दः। इदं छन्दः कन्नडभाषायाम् अतीव जनप्रियः। सोमेश्वरशतकम् इति भवद्भिः श्रुतं स्यात्। ಕೆಲವಂ ಬಲ್ಲವರಿಂದೆ ಕಲ್ತು ಕೆಲವಂ ಶಾಸ್ತ್ರಗಳಂ ಕೇಳುತಂ ಇತ್ಯಾದಿ ವರ್ತತೆ ಖಲು ತತ್ ಮತ್ತೇಭ ವಿಕ್ರೀಡಿತಂ ಛಂದಃ। ಸಂಸ್ಕೃತಭಾಷಾಯಾं तस्य प्रयोगः अतीव विरलः। शार्दूलविक्रीडिते सर्वे रचयन्ति, किन्तु मत्तेभ विक्रीडिते संस्कृतकवयः प्रायशः न रचयन्ति। तत्र शतं वृत्तानि उपयोक्तव्यानि खलु, अतः तत्रापि एकं पद्यं रचितं, तदहं श्रावयामि इदानीं। रजनीसुन्दरमातनोति शशिनं विद्वत्सभा पण्डितं कमलं भूषयति द्विरेफसरणिः शार्वं शिरोजाह्नवी चरितं मर्त्यमलङ्करोति वसुधां न्यायौरतः पार्थिवो गृहिणीधाम परिष्करोति मधुरां वाचन्तु शब्दागमः इति पद्यम्। रजनी शशिनं सुन्दरम् आतनोति। शशिनं चन्द्रं, रजनी रात्रिः सुन्दरं करोति। यदि रात्रिः नास्ति तदानीं चन्द्रस्य मुखं पश्येत, सः न दृश्यते एव, कदाचित् दृश्यते चेदपि कान्तिहीनः। रजन्या एव चन्द्रस्य शोभा वर्धते। रजनी सुन्दरम् आतनोति शशिनं विद्वत्सभा पण्डितं। पण्डितः नानाशास्त्रकुशलः, सर्वाणि पुस्तकानि व्याख्यातुं समर्थः, किन्तु श्रोतारः न सन्ति। किं प्रयोजनम्? अज्ञाः एव उपविष्टाः चेत् तदानीम् अयं पण्डितः सन्नपि किं करोति? यदि विदुषां सभा वर्तते तत्र अस्य अयं प्रयोगः कीदृशः वर्तते? विशिष्टः प्रयोगः अनेन कृतः। व्याकरणस्य इदं सूत्रं मनसि कृत्वा अनेन अयं प्रयोगः कृतः इति ज्ञातुं समर्थाः भवन्ति। अतः विद्वत्सभा एव पण्डितं सुन्दरं करोति। अन्यथा अज्ञोपि समानः प्राज्ञोपि समानः, उभयोः अन्तरं नास्ति। काकः अपि वर्तते, कोकिलः अपि वर्तते। यदि वसन्तकालः भवति तदानीं कः काकः कः कोकिलः इति ज्ञातुं शक्नुमः। अतः विद्वत्सभा एव पण्डितं सुन्दरं करोति। कमलं भूषयति द्विरेफसरणिः। द्विरेफः इति भ्रमरस्य नाम। तत्र भ्रमरशब्दे भ्र इत्यत्र एकः रेफः वर्तते, भ्रमरा इति अन्यः वर्तते, अतः द्विरेफः इति भ्रमरस्य नामकृतम्। द्विरेफसरणिः तत्र मालिका, द्विरेफमाला या भवति सा एव कमलं भूषयति। कमलपुष्पं वर्तते, तत्र द्विरेफाः पङ्क्तौ पङ्क्तौ आगत्य तत्र उपविशन्ति चेत् तदानीं कमलस्य शोभा वर्धते। यदि कोऽपि तत्र आगत्य न स्पृशति कमलस्य सौन्दर्यं व्यर्थं भवति। शार्वं शिरोजाह्नवी। शर्वस्य इदं शार्वं शिवस्य सम्बन्धी इत्यर्थः। तस्य शिरः, शिवस्य शिरः वर्तते खलु, तादृशं शिरः जाह्नवी गंगा सा एव पवित्रं करोति। चरितं मर्त्यम् अलङ्करोति। मर्त्यं मनुष्यं पुरुषं किम् अलङ्करोति? न केयूराणि, न हाराः, न सुवर्ण कङ्कणम्, अपि तु
तस्य शुद्धं चरित्रं वर्तते। चारित्रं यस्य शुद्धं तच्चारित्रमेव तस्य मनुष्यस्य निजं भूषणम्। अन्यानि भूषणानि यः कोऽपि धारयितुं शक्नोति। तत्र आपणेषु काश्चन स्त्रियः भवन्ति, उपविश्यन्ते, नानाविधानि आभरणानि, तानि आभरणानि तस्याः न आभरणानि, तस्याः पत्या न क्रीतानि, अपि तु केवलं चित्रग्रहणकाले भवती धारयतु इति धारयन्ति। तादृशैः आभरणैः किं प्रयोजनं? यत् अस्मदीयम् आभरणं तत् शुद्धं चारित्रम् एव। चरितं मर्त्यम् अलङ्करोति वसुधां न्यायव्रतः पार्थिवो। न्यायव्रतः, न्यायम् एव अहं रक्षामि इति व्रतं यस्य वर्तते तादृशः राजा वसुधाम् अलङ्करोति। तदानीमेव पृथिवी राजन्वती इति कथ्यते। केवलं राजा तत्र वर्तते इति चेत् राजवती इति भवति। कामं नृपः सन्तु सहस्रशून्ये राजन्वती माफुरनेन भूमिं नक्षत्रताराग्रहसङ्कुलापि ज्योतिष्मती चन्द्रमसैव रात्रिः इति कालिदासः रघुवंशे। रात्रिः अत्र बहूनि नक्षत्राणि भवन्ति, क्वापि क्वापि किञ्चित् किञ्चित् प्रकाशन्ते, किन्तु पूर्णचन्द्रः यदा भवति तदानीमेव ज्योतिष्मती इति कथ्यते रात्रिः। एवं बहवः राजानः सन्ति, तैः इयं पृथिवी राजवती इति कथ्यते, किन्तु अयं राजा तत्र पाण्ड्यराजम् उद्दिश्य कथ्यते। अयं राजा वर्तते इति कृत्वा पृथिवी राजन्वती। राजन्वान् सौराज्ये इति पाणिनेः सूत्रं। तत्र नकारस्य अवशेषः तदानीमेव भवति। अमरकोशे अमरकोशः वर्तते खलु। अमरकोशम् एकं यः जानाति सः सर्वं संस्कृतं जानाति। सुराग्निदेशे राजन्वान् स्यात्ततोऽन्यत्र राजवान् इति। अन्यत्र राजवान्, सुराग्निदेशे एव राजन्वान्, सुराग्निदेशे राजन्वान् स्यात्ततोऽन्यत्र राजवान् इति अमरकोशः। अतः चरितं मर्त्यम् अलङ्करोति वसुधां न्यायव्रतः पार्थिवो गृहिणी धाम परिष्करोति। श्रेष्ठा गृहिणी यस्मिन् गृहे वर्तते तदेव गृहं परिष्कारवत्। गृहिणीं विना अतीव अद्भुताः अलङ्काराः किं प्रयोजनं? साधारणमपि गृहं गृहमिति कथ्यते यदा गृहिणी तत्र भवति। तस्मात् गृहिणी धाम परिष्करोति। धाम गृहम् इत्यर्थः, कृष्णधाम। गृहिणी धाम परिष्करोति मधुरां वाचन्तु शब्दागमः। मधुरं श्रोत्रयोः अतीव मञ्जुलं वाचं वदति, किन्तु तत्र व्याकरणबद्धत्वं नास्ति। अशुद्धाः शब्दाः प्रयुज्यन्ते इति चेत् अलङ्कारः नास्ति। शब्दागमः व्याकरणं, शब्दानाम् आगमः। व्याकरणमेव मनुष्यस्य वाचं शुद्धां करोति, तदेव अलङ्करोति। ततः शतवृत्तशतके सृग्धरायां, सृग्धरा इति छन्दः, एकस्यां पङ्क्तौ 21 अक्षराणि तत्र भवन्ति। सृग्धरायां पद्यस्य रचना न सुलभा, किन्तु कवीनां तत्र वेदान्तदेशिकः वर्तते, तेन अधिकरणसारावली तत्त्वमुक्ताकलापः इति ग्रन्थद्वयं रचितं। ग्रन्थद्वयमपि
वेदान्तविषयकं सर्वोपि ग्रन्थः सम्पूर्णः ग्रन्थः सृग्धराच्छन्दसि निर्मितः। तत्त्वमुक्ताकलापे सृग्धराच्छन्दसि निबद्धानि 500 संख्याकानि पद्यानि वर्तन्ते। अधिकरणसारावल्यामपि 500 संख्यानि सृग्धराच्छन्दसि निबद्धानि पद्यानि। सृग्धरा दुग्धराशिः इति वदति। तत्र एकं पद्यं मया रचितं। माहिंसीर्जीवजातं भुवि जठरपरीतोषकेतोर्मुदेवा माद्राक्षीरन्यपत्नीं विषमशरशराघातनुन्नो रिरंसुः माश्रौषीः वाक्यमुक्तं सुजनपरिभवा यत्र दुष्टैरशिष्टैः मा स्मार्षीः पापमन्यैः कुहकिभिरपि यत् कारितं वा कृतं वा इति पद्यम्। तत्र ये संस्कृतव्याकरणं जानन्ति तैः अत्र माङि लुङ् इति सूत्रं वर्तते। लुङ् लकारः तत्र प्रयोक्तव्यः। नमाङ्योगे इति तत्र अडागमः न भवति इति तदानुगुण्येन इदं पद्यं रचितं। मा हिंसीः जीवजातं भुवि जठरपरीतोषहेतोः। मम जठरं पूरणीयमिति कृत्वा शशं वा हरिणं वा हत्वा जनाः खादन्ति। तथा मा कार्षीः मा हिंसीर्जीवजातं भुवि जठरपरीतोषहेतोः। तत्र परितोषः परीतोषः इति रूपद्वयं भवति। उपसर्गस्य घै अमनुष्ये बहुलम् इति सूत्रेण बहुलम् इति वर्तते। तस्मात् आप्शनल् परितोषः परीतोषः इति उभयमपि भवति। तत्र परीतोषः इति शब्दः प्रयुक्तः। भुवि जठरपरीतोषहेतोर्मुदे वा केचन केवलम् आनन्दाय मृगयां कुर्वन्ति। तथा मा कार्षीः मा द्राक्षीरन्यपत्नीम् अन्यपत्नीं मा द्राक्षीः सा न द्रष्टव्या। विषमशरशराघातनुन्नः विषमशरः मन्मथः तस्य शराणाम् आघातेन नुन्नः प्रेरितः। नुदप्रेरणे इति धातुः। रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति पूर्वस्य दकारस्य प्रत्यय तकारस्य च नकार आदेशः कथ्यते। नुन्नः इति। तथैव छिद् छिन्नः भिद् भिन्नः इत्यादि रूपाणि। माद्राक्षीरन्यपत्नीं विषमशरशराघातनुन्नो रिरंसुः रन्तुम् इच्छुः रिरंसुः। मा श्रौषीः वाक्यमुक्तं सुजनपरिभवा यत्र दुष्टैरशिष्टैः अशिष्टैः दुष्टैः सुजनानां परिभवाय परिभवः परिभावस्तिरस्क्रिया इत्यमरः। सुजनानां तिरस्क्रियायै अशिष्टैः उक्तं वाक्यं मा श्रौषीः तच्छ्रवणं मा कार्षीः तच्छ्रवणं न कर्तव्यम्। मा स्मार्षीः पापमन्यैः कुहकिभिः अपि यत् कारितं वा कृतं वा। कुहकिभिः कुहकवद्भिः यत् पापम् अन्यैः कारितम् अथवा स्वयं कृतं तादृशं पापं मा स्मार्षीः तत्स्मरणं न कुरु इत्यर्थः। निन्दास्तुतिशतकम् इति एकं शतकं रचितं। तत्र इस्रेल् देशे मासद्वयं मया स्थितं। तैः हिब्रू यूनिवर्सिटी आफ् जेरूसलेम् इति वर्तते। तत्रत्य संस्कृतविभागेन आहूतः। तत्र मासद्वयं स्थितः। तदानीं तत्र पद्यानां रचना सुलभा। मैसूरुनगरे न शक्यते। अत्र किञ्चित् प्रयतामहे तदानीमेव
तत्र दूरवाणी झङ्कारं करोति अथवा अन्यः कश्चित् आगत्य द्वारं ताडयति इति। तत्र न कोऽपि मां पृष्ट तत्र विश्वविद्यानिलये गत्वा यदा पाठाः क्रियन्ते ततः प्रकोष्ठं यदा आगम्यते तदानीं तत्र स्थित्वा पद्यं रचयितुं शक्यं। तत्र निन्दास्तुतिशतकं रचितम्। चेष्टाञ्जहाति विकटां न किमर्कटोऽयं छिन्तेतरोस्सु विटपान् पटुलङ्घनेन दुष्टश्छिनत्ति सुपटांश्च घटान् भिनत्ति द्विष्टः करोति सकलेष्टि विनष्टिमेषः। अत्र शब्दालङ्काराय कश्चन प्रयत्नः कृतः। किमर्थमिति चेत् अर्थः सुन्दरः भवतु नाम यदि शब्दाडम्बरः नास्ति जनाः न शृण्वन्ति। तत्र गणेशस्य विग्रहः सर्वे गत्वा गणेशाय नमः गणेशाय नमः इत्युक्त्वा गच्छन्ति। न कोऽपि शृणोति गणेशाय नमः इति। कश्चित् पण्डितः आगत्य पतत्रिपत्रपुत्रशत्रुपुत्राय नमः इति उक्तवान्। पतत्रि इत्यस्य पक्षी इत्यर्थः। पतत्रि पक्षी पतग इति अमरकोशे वर्तते। पत्रम् इति शब्दस्य वाहनम् इत्यर्थः वर्तते। पतत्रिपत्रः इत्यस्य पक्षिवाहनः विष्णुः इत्यर्थः। पतत्रिपत्रपुत्रः मन्मथः इत्यर्थः। विष्णोः पुत्रः मन्मथः। पतत्रिपत्रपुत्र तस्य शत्रुः मन्मथस्य शत्रुः शिवः तस्य पुत्रः गणेशः। पतत्रिपत्रपुत्रशत्रुपुत्राय नमः। ओहो कीदृशः पण्डितः इति जनाः आश्चर्यम् अनुभवन्ति। तस्मात् यद्यपि अर्थ एव मुख्यः अर्थ एव मम दृष्टिः तथापि नागराजः पद्यं रचयति किन्तु तत्र इति सामान्यजनाः कथयन्ति। अतः तत्र टकार अनुप्रासं कृत्वा इदं पद्यं रचितम्। चेष्टां जहाति विकटां न हि मर्कटोऽयम् अयं मर्कटः कपिः मर्कटो वा नरः कीशः इत्यपरः। अयं मर्कटः विकटां चेष्टां न जहाति न त्यजति। छिन्तेत् तरोः सुविटपान्। विटपः इत्यस्य शाखा इत्यर्थः। विटपः शाखा विटपी वृक्षः। छिन्ते तरोस्सु विटपान् पटुलङ्घनेन तादृशलङ्घने शाखातः शाखं लङ्घते खलु कपिः तस्मात्। दुष्टः छिनत्ति सुपटांश्च। अस्माभिः तत्र शोषणाय सूर्यातपे शोषणाय वस्त्राणि विस्तार्यन्ते। सः आगत्य तत्र तेन तस्य किमपि प्रयोजनं नास्ति तथापि एवं करोति। दुष्टः छिनत्ति सुपटांश्च घटान् भिनत्ति। द्विष्टः कोपनः सन् सकलेष्टि विनष्टिम् एषः करोति इति कपेर्विषये पद्यं तत्र रचितं। तस्य समयः अभूद्वा तत्र निन्दास्तुतिशतकम्। अतः निन्दा एवं कृता मर्कटस्य स्तुतिः हे मर्कटासि विमलश्च विशुद्धभावः सन्दृश्यते त्वयि तु किञ्चन मानवत्वं स्यात् तथा सपदि भूत् त्वयि मानवत्वं मिथ्यावचः स्वकमताग्रह लोभरूपम्। मनुष्येषु अयं दोषः वर्तते मिथ्यावचः। यद्यपि उपनिषत्सु कथितं सत्यमेव जयते नानृतम् इति मुण्डकोपनिषदि कथितं तथापि
अस्माकं मिथ्यावचः एव स्वभावजन्यं वर्तते। किं कुर्मः? मर्कटं प्रति वदति, तत्र मानवत्वम् इति शब्दः द्वयोः अर्थयोः प्रयुक्तः। मानवस्य भावः मानवत्वं, मानवत्वं मानः अस्य अस्ति इति मानवान्, तस्य भावः मानवत्वं। मा नवत्वम् इति तृतीयः अर्थः। नवत्वं मा भूत् इति। हे मर्कटासि विमलश्च विशुद्धभावः सन्दृश्यते त्वयि तु किञ्चन मानवत्वं। किञ्चित् मानवत्वमपि त्वयि वर्तते। कृपेः आगताः मानवाः इति कश्चन सिद्धान्तः अस्ति। मनुष्यस्य स्वभावः अल्पः कपिष्वपि दृश्यते। अत एव वानरः, वननरः वानरः स्यात् तत् तथा सपदि भूत्वयि मानवत्वं। मानवत्वं मनुष्यस्य सर्वे दोषाः त्वयि मा भूवन्। नवत्वं मा भूत् मिथ्यावचः स्वकमताग्रहलोभरूपम्। अस्माकं यत् मतं तदेव श्रेष्ठम् इति मनुष्याणाम् आग्रहः। लोके बहूनि मतानि सम्भवन्ति। सर्वेषु मतेषु कश्चन गुणः कश्चन दोषः वर्तते एव, किन्तु मदीयं मतमेव सर्वश्रेष्ठम्, अन्यत् मतं मूर्खमतम् इति वदन्तः मनुष्याः दृश्यन्ते। हे मर्कट, तादृशं मानवत्वं त्वयि मा भूत् इति अत्र अभिप्रायेण तथा रचितम्। एवं बहवः ग्रन्थाः सन्ति। समयः पूर्णः इति कृत्वा अत्र विरमामि। यदि किञ्चित् पिपृच्छिषन्ति अवकाशः वर्तते। प्रश्नः संस्कृतभाषायामेव भवेत् इति नियमः नास्ति। या भाषा इष्टा तस्यां भाषायां पृच्छन्तु। अहम् उत्तरं तु संस्कृतभाषायां ब्रवीमि। मालिनी शतकं पुस्तके अपि प्रायशः इदानीं न उक्तवान् भवान्, परन्तु तत्र कविविषये यदिह जगति रम्यं चारु वा सुन्दरं वा इति तत्र रचितं। तत्रापि कवि किमर्थं रचना कर्तव्यम् इति मया तत्र प्रतिभा सत्यं तत्र उक्तं खलु। इदानीं मया तु आनीतं तत्र नागराजशतकत्रयी इति अत्र दृष्टान्तशतकम् अर्थान्तरन्यासशतकं सर्वं वर्तते। मालिनीशतकम् इति अस्मिन्नेव मासि आदौ प्रकाशितं। तत्र बेङ्गळूरुनगरे कश्चन सहृदयः शशिकिरणः इति सः, तस्य दयया एतत् प्रकाशितमभूत्। तथा काश्चन रचनाः सन्ति। शीलाकुमारी शार्दूलविक्रीडितशतकस्य मालिनीशतकस्य न अन्यस्य शतकस्य च कन्नडानुवादसहितं पुस्तकं गृहीतवती। अहं प्रकाशयिष्यामि इति तथा कृतम्। एवं कदाचित् यथाशक्ति देवभाषायाश्च देशभाषायाश्च सेवा कर्तव्या। अनेन अभिप्रायेण एतत् क्रियते। भवन्तः सर्वेपि करुणावरुणालयाः, अत एव नीरसाम् अपि मम वाचं एतावत्पर्यन्तं क्षमया श्रुतवन्तः। एतादृशभाषणं कर्तुम् अवकाशः अत्र मत् समाननामभिः नागराजराव महोदयैः अत्र दत्तः। अतः तेभ्यः मदीयां कृतज्ञताम् अहं नमस्काररूपेण निवेदयामि। भवद्भ्यः सर्वेभ्यः नमः। तदा तदा एतादृशं मेलनं भवतु। संस्कृतभाषा श्रवणम् अपि पुण्यकारणं।
वयं वक्तुं न शक्नुमः इति चिन्ता अस्तु नाम श्रुतं हरति पापानि इति न्यायेन देवभाषायाः श्रवणमपि एतादृशपुण्यकारणम् अतः एतादृशाः अवकाशाः अस्माभिः पुनः पुनः लभ्यन्ताम् इति प्रार्थ्य अहं विरमामि। नमो नमः। सूर्यदिनम् अद्य सरसदिनम् अभवत् अस्माकं कृते। यतोहि प्रभातकाले एव देववाण्या विरचितानि पद्यानि अस्माभिः श्रुतानि। यथा भवता उक्तं श्रुतं हरति पापानि। देववाण्याः अथवा यस्याः कश्चित् अपि भाषायाः उत्तमवाणी, विशिष्य देववाणी यदा श्रूयते तद्दिनं सुदिनम् इत्येव भाति सर्वेषां। गीतानां रचनसमये भवतः कृते स्फुरणं कथं भवति? इदानीं निर्दिष्टस्थाने कुत्रापि उपविश्य चिन्तनीयमिति भवति वा, अथवा कुत्रापि भवान् अटति तत्समये यत्किमपि स्फुरति कथयामि। तत्र अतीव रामचन्द्रशतकम् इति मया रचितं। तत्र कथं स्फुरणं भवति इति वक्तुमिच्छामि। मुकुन्दमाला इति प्रसिद्धः ग्रन्थः वर्तते। श्रीवल्लभेति वरदेति दयापरेति भक्तप्रियेति भवलुण्ठनकोवितेति नाथेति नागशयनेति जगन्निवासेति आलापिनं प्रतिदिनं कुरु मां मुकुन्द इति तत्र शैशवे मया एतत् अभ्यस्तं। तत्र गुडिबण्डे नगरे यदा तत्र सूर्यभट्टाः संस्कृतं पाठयन्ति स्म तत्र मुकुन्दमालां पाठयन्ति स्म प्रथमकक्षायाः कृते। तथा रामस्य विषये किमर्थं न रचनीयम् इति स्फूर्तिः आगता। स्वामिन् प्रभो दशरथात्मज मैथिलीश श्रीकोसलेन्द्र भरताग्रज रावणारे भक्ताञ्जनेय हृदयस्थित राघवेति जिह्वा वदत्वविरतं मम रामचन्द्र। एवं कृत्वा तर्हि रामायणस्य कथा मम दृष्ट्या कथं भाति? रामचन्द्रमेव उद्दिश्य सर्वाणि पद्यानि कथनीयानि। यस्मिन् छन्दसि अन्ततः रामचन्द्रशब्दः लगति तादृशान्येव छन्दांसि चित्वा 100 पद्यानि रचितानि रामचन्द्रशतकम् इति। तथा एतत् कर्तुं स्फूर्तिः अभवत्। एवं निन्दास्तुतिशतकम् इति वर्तते खलु। तत्र कारणं किम् इति चेत् वेङ्कटाध्वरी विश्वगुणादर्शचम्पूम् अरीरचत्। तस्यां चम्प्वां बहूनां पदार्थानां भगवतश्च परमात्मनश्च दोषाः एकेन कथ्यन्ते। तत्र कृशानुः विश्वावसुः इति 2 गन्धर्वौ। तौ 2 गन्धर्वौ विमानमारुह्य समानरूपम् इति वदति। तादृशं विमानमारुह्य तौ विश्वसञ्चारं कुरुतः। तदानीम् एकैकमपि पश्यन्ति। कृशानुः तत्र दोषं वदति, विश्वावसुः तत्र गुणं वदति। एवं श्रेष्ठा चम्पूरेव तेन रचिता। मया शतकं रचयितुं न शक्यते वा इति 50 पदार्थान् स्वीकृत्य एकैकस्यापि वस्तुनः एकस्मिन् पद्ये स्तुतिः, अन्यस्मिन् पद्ये निन्दा इति कृत्वा तत् शतकं रचितम्। एवं कवीनां ग्रन्थान् यदा पश्यामः तदा तत्र किञ्चित् तन्त्रं ते उपयुञ्जते, टेक्निक् इति कथ्यते।
तद्दृष्ट्वा तेन पथा वयं किमर्थं न सञ्चरेम इति आलोच्य एवं रचनाः क्रियन्ते. रचनासमये पादद्वयम् अभवतु इतोपि पादद्वयं शिष्टं न स्फुरति तथा भाति वा? तादृशं शिष्टं पदम् अथवा पादं यत् भवति यत्र कुत्रापि गमनसमये पठत्यते एवं स्फुरति वा कथम् इति तत्र वर्तते. इदानीं यदा वयं पद्यं रचयितुम् उपविष्टाः तदानीमेव पूर्णतया भवति इति नियमः नास्ति. किन्तु सा चिन्ता मनसि उत्पन्ना. इदानीं भवतश्च मम च अयं महान् व्यत्यासः वर्तते. भवान् भगवच्चिन्तायां निविष्टमनाः, वेदपठनेन मन्त्राणां पठनेन पूजायां भवान् भगवतः चिन्तां करोति. अहं तत् न करोमि. किन्तु इदानीं भगवतः विषये, रामस्य विषये, कृष्णस्य विषये अपि शतकं रचितं. शतालङ्कारकृष्णशतकम् इति. कृष्णस्य विषये इदं पद्यं रचनीयम् इति चेत् तावान् कालः कृष्ण एव मनः भवति. किं वक्तुं शक्यते नूतनतया, कैः पदैः वक्तुं शक्नोमि इत्येव तत्र चिन्ता भवति. तदा अस्मिन् छन्दसि इदं पद्यं रचनीयम् इति यदा निश्चयः क्रियते तदानीं तत्र किं भवति, पूर्वं तेषु छन्दस्सु तावन्ति पद्यानि कण्ठस्थीकृतानि. इदानीं वसन्ततिलकछन्दः इति, इदानीं शैशवे एव अत्र पाठशालायां चम्पूरामायणम् अधीतं. चम्पूरामायणे लक्ष्मीं तनोतु नितरामितरानपेक्षं तस्मिन् छन्दसि वसन्ततिलकछन्दसि तादृशानि पद्यानि बहूनि कण्ठस्थीकृतानि. अतः यदा वसन्ततिलकछन्दसि इदं पद्यं रचनीयमिति मतिः भवति तदनुगुणाः एव शब्दाः मनसि स्फुरन्ति. कदाचित् अत्र अस्मिन् स्थले किं पदं भवितुमर्हति इति चिन्तापि भवति. तदानीम् अमरकोशस्य ध्यानेन बहवः एकस्यैव वस्तुनः बहवः शब्दाः तत्र भवन्ति. तत्र कस्य पदस्य योजना कर्तुं शक्यते, तत्र 2 पदे 3 पदानि वा तत्र भवन्ति चेत् कस्य पदस्य स्वारस्यं कियद्वर्तते इत्यालोच्य तस्यैव पदस्य तत्र निवेशनम् इति एवं प्रकारेण पद्यानि रच्यन्ते. Angleya pruchami. Bhavatu. Till the time it is completed, do you feel restless? Till the time the whole poem is composed, do you feel restless saying I have to finish this at any cost, otherwise even I cannot sleep properly? Yes, you see, that is the nature of all poets. Some thought occurs and that will be pressing in the heart, that it should come out in the form of a verse, and therefore in which way I can express it, which is the best way to express this idea. On account of the study of Sanskrit poetics, there are many ways, many doors that are open. Mahakavehe purastat shabdaha ahamikaya upatishtante. Please use me, please use me. With that, those words, those phrases themselves come. On account of the study of poetics and Sanskrit grammar, there are various forms
that are available to express the same idea. And therefore, which is the fittest word to use here? Which is the fittest form? Is it acceptable to grammar? Is it acceptable to meter? All these things, of course, occur in the mind, and therefore that pressure will be there. And when that word is found, idameva atra prayoktavyam, Vishnoho urasi kaustubha eva tishthet nanyadratnam इति कवीनां अभ्यासः भवति. एवम् एतादृशी स्थितिः दृश्यते. ರಚನೆ ಮಾಡಬೇಕಾದ್ರೆ ಇಂಥ ಸಮಯದಲ್ಲಿ ಜಾಸ್ತಿ ನನಗೆ ವಿಕಾಸ ಆಗುತ್ತೆ ಅಂತ ಏನಾದರೂ ನನಗೆ ಪರ್ಸನಲಿ ಆ ರೀತಿ ಇಲ್ಲ ಸರ್, ವ್ಯಕ್ತಿಶಃ ಆ ರೀತಿ ಇಲ್ಲ. ಎಷ್ಟೋ ಸಂದರ್ಭದಲ್ಲಿ ಏನಾಗಿದೆ ಅಂತಂದರೆ, ಕೆಲವೆಲ್ಲ ಈ ಸಜ್ಜನ ಶತಕ ದುರ್ಜನ ಶತಕ ಇದೆಯಲ್ಲ, ಇವನ್ನ ನಾನು ರಚನೆ ಮಾಡಿದ್ದು ಬೆಳಗ್ಗೆ ಹೊತ್ತು ಒಂದು ವಾಕಿಂಗ್ ಹೋಗ್ತಾಯಿದ್ದೆ. ಆವಾಗ ನನಗೆ ಕಾಲಿಗೆ ತುಂಬ ತೊಂದರೆ ಆಗಿತ್ತಲ್ಲ, ನಿಮ್ಗೆ ಗೊತ್ತಲ್ಲ, 2012 ಸ್ಲಿಪ್ ಡಿಸ್ಕ್ ಆಗಿಬಿಟ್ಟು ಆವಾಗ ಹೆಚ್ಚಿಗೆ ನಡೆಯೋಕ್ಕಾಗ್ತಿರ್ಲಿಲ್ಲ. ಅಲ್ಲಿ ಹೋಗಿ ಒಂದು ಇದ್ರ ಮೇಲೆ ಕೂತ್ಕೊಂಡ್ಬಿಡೋದು, ಆ ರೀತಿ ಇತ್ತು. ಅಲ್ಲಿ ಕೂತಿದ್ದಾಗ ಹಾಗಿದ್ದರೆ ಈ ಸಮಯ ವೇಸ್ಟ್ ಆಗ್ತಾಯಿದೆ, ಇದನ್ನು ಯಾಕೆ ಉಪಯೋಗಿಸ್ಕೋಬಾರ್ದು ಅಂಥೇಳಿ ಆವಾಗಲೇ ಆ ಸಜ್ಜನ ಶತಕ ದುರ್ಜನ ಶತಕ ಇವೆಲ್ಲವನ್ನು ಕೂಡ ಅಲ್ಲಿ ಯೋಚನೆ ಮಾಡ್ಕೊಂಡು ಬರೋದು. ಅದು ಈ ಶ್ಲೋಕ ಈ ಛಂದಸ್ಸಿನಲ್ಲಿ ಕರೆಕ್ಟಾಗಿ ಇದು ಕೂತ್ಕೊಳ್ತು ಅಂತ ಮನೆಗೆ ಬರೋ ಹೊತ್ತಿಗೆ ಒಂದು ಶ್ಲೋಕದ ರಚನೆ ಆಗಿರೋದು, ಮನೆಗೆ ಬಂದಿರೋದನ್ನ ಒಂದು ಬರೆದಿಟ್ಬಿಟ್ರೆ ಆ ರೀತಿ ಇರೋದು. ಹಾಗೆ ಎಷ್ಟೋ ಒಂದು 6 ತಿಂಗಳು ಆ ರೀತಿ ಒದ್ದಾಡಿದೆ ನಾನು ಆ ಕಂಡೀಷನಲ್ಲಿ. ಆ ಟೈಮ್ನಲ್ಲಿ ಆಗಿದ್ದದು. ಇನ್ನು ಎಷ್ಟೋ ಸಲ ಏನಾಗುತ್ತೆ ಅಂದರೆ, ಒಳ್ಳೆ ಗಲಾಟೆ ಇರೋ ಟೈಮ್ನಲ್ಲಿ, ಎಲ್ಲ ಇದಾಗ್ತಿರೋ ಟೈಮ್ನಲ್ಲಿ ಇಷ್ಟು ಇದಾಗ್ತಾ ಇದೆಯಲ್ಲ, ಅದಕ್ಕೋಸ್ಕರ ಮನಸ್ಸನ್ನು ಬೇರೆ ಕಡೆ ಹಾಕಬೇಕು ಅಂಬೋದಕ್ಕೋಸ್ಕರವೇ ಪದ್ಯಗಳು ರಚನೆ ಮಾಡಿದ್ದುಂಟು. ಆದರೆ ನೀವು ನೋಡಿದ್ದೀರಲ್ಲ, ಶತಾಬ್ದಾನಿ ಗಣೇಶ್ ಅವರು ಅಂಡರ್ ಸಚ್ ಪ್ರೆಷರ್, ಅಂಡರ್ ದೋಸ್ ರಿಸ್ಟ್ರಿಕ್ಷನ್ಸ್ ಹಿ ಕಂಪೋಸಸ್ ಸೋ ಫೆಲಿಸಿಟಸ್ಲಿ. ಅದು ಇಟ್ ಆಲ್ ಡಿಪೆಂಡ್ಸ್ ಅಪಾನ್ ದಿ ಎಬಿಲಿಟಿ ಆ್ಯಂಡ್ ಪ್ರಾಕ್ಟೀಸ್ ಅದಿರುವಂಥದ್ದು. ಆ ರೀತಿ ಯಾವ್ಯಾವುದೋ ರೀತಿ ಒಳಗೆ ಇಂಥದ್ದೇ ಸಂದರ್ಭದಲ್ಲಿ ಅಂತ ಅದಕ್ಕೋಸ್ಕರ ಏನಿಲ್ಲ ನಂದು. भवतः भार्या न संभाषते स्म वा? भवतः भार्या सर्वदा न संभाषते स्म वा? रचनासमये अथवा भोजनम् उपहारं स्नानं एतन् न वक्तव्यं, किन्तु केषुचित् दिनेषु मया विवाहं कृत्वा महत् पापं कृतं, सरस्वत्याः द्रोहः कृतः, अन्यथा कियत् रचयितुं शक्यं स्यात् इत्यपि आलोचना भवति. तादृशाः अनुभवाः विभिन्नाः भवन्ति, किन्तु किं कर्तुं शक्यते. समानस्कन्धाश्चेत् सामान्यतः तादृशं न भवति. तथापि तेषां दृष्टिकोणं जीवनं भवति सर्वकुटुम्बेषु. अस्तु, भवतां सर्वेषाम् अनुग्रहात् धन्योऽस्मि. नमस्कारः.